वाग्यज्ञेन कल्पताम्। श्री भुवनेश्वरी कवचस्तोत्रम्। ॐ श्री गणेशाय नमः। ॐ अस्य श्री भुवनेश्वरी मन्त्रस्य शक्तिर्ऋषिः, गायत्री छन्दः, भुवनेश्वरी देवता, खं बीजम्, ईं शक्तिः, रं कीलकम्। सर्वेषां भक्तजनानां सर्वाभीष्टसिद्ध्यर्थे श्रीभुवनेश्वरी प्रसादसिद्ध्यर्थे च जपे विनियोगः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, ह्रूं मध्यमाभ्यां नमः, ह्रैं अनामिकाभ्यां नमः, ह्रौं कनिष्ठिकाभ्यां नमः, ह्रः करतलकरपृष्ठाभ्यां नमः, ह्रां हृदयाय नमः, ह्रीं शिरसे स्वाहा, ह्रूं शिखायै वषट्, ह्रैं कवचाय हुं, ह्रौं नेत्रत्रयाय वौषट्, ह्रः अस्त्राय फट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। उद्यदिनद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभजे भुवनेशीं। देव्युवाच। भुवनेश्याश्च देवेश या या विद्याः प्रकाशिताः, श्रुताश्चाधिगताः सर्वाः श्रोतुमिच्छामि साम्प्रतम्। त्रैलोक्यमङ्गलं नाम कवचं यत्पुरोदितं, कथयस्व महादेव मम प्रीतिकरं परम्। ईश्वर उवाच। पार्वति शृणु वक्ष्यामि सावधानावधारय, त्रैलोक्यमङ्गलं नाम कवचं मन्त्रविग्रहं, सिद्धिविद्यामयं देवि सर्वैश्वर्यप्रदायकं, पठनाद्धारणान्मर्त्यः त्रैलोक्यैश्वर्यवान् भवेत्। त्रैलोक्यमङ्गलस्यास्य कवचस्य ऋषिः शिवः, छन्दो विराट् जगद्धात्री, देवता भुवनेश्वरी। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। ह्रीं बीजं मे शिरः पातु भुवनेशीललाटकम्, ऐं पातु दक्षनेत्रं मे, ह्रीं पातु वामलोचनं, श्रीं पातु दक्षकर्णं मे, त्रिवर्णात्मा महेश्वरी। वामकर्णं सदा पातु, ऐं घ्राणं पातु मे सदा, ह्रीं पातु वदनं देवी, ऐं पातु रसनां मम। वाक्त्रिपुरा त्रिवर्णात्मा कण्ठं पातु परात्मिका, श्रीं स्कन्धौ पातु नियतं, ह्रीं भुजौ पातु सर्वदा, क्लीं करौ त्रिपुरेशानी त्रिपुरैश्वर्यदायिनी, श्रीं पातु हृदयं ह्रीं मे मध्यदेशं सदावतु, क्रों पातु नाभिदेशं सा त्र्यक्षरी भुवनेश्वरी, सर्वजीवप्रदा पृष्ठं पातु सर्ववशङ्करी, ह्रीं पातु गुह्यदेशं मे नमो भगवती कटिं, माहेश्वरी सदा पातु सक्थिनी जानुयुग्मकम्, अन्नपूर्णे सदा पातु स्वाहा पातु पदद्वयम्, सप्तदशाक्षरी पायात् अन्नपूर्णाखिलं वपुः, तारं माया रमा कामः षोडशार्णा ततः परम्, शिरस्था सर्वदा पातु विंशत्यर्णात्मिका परा, तारं दुर्गे युगं रक्षिणी स्वाहेति दशाक्षरी। जय दुर्गा घनश्यामा पातु मां पूर्वतः सदा। मायाबीजादिका चैषा दशार्णा च तथा परा। उत्तप्तकाञ्चनाभासा जय दुर्गा नलेवतु। तारं ह्रीं दुर्गायै नमः अष्टवर्णात्मिका परा। शङ्खचक्रधनुर्बाणधरा मां दक्षिणेवतु। महिषमर्दिनी स्वाहा वसुवर्णात्मिका परा। नैर्ऋत्यां सर्वदा पातु महिषासुरनाशिनी। माया पद्मावती स्वाहा पश्चिमे मां सदावतु। पाशाङ्कुशपुटा माया पाहि परमेश्वरि स्वाहा। त्रयोदशार्णा ताराद्या अश्वारूढानिलेवतु। सरस्वती पञ्चशरे नित्यक्लिन्ने मदद्रवे। स्वाहा च त्र्यक्षरी नित्या मामुत्तरे सदावतु। तारं माया च कवचं खे च रक्षेत्ततो वधूः। हुं क्षें ह्रीं फट् महाविद्या द्वादशार्णाखिलप्रदा। त्वरिताष्टादिभिः पायात् शिवकोणे सदा च माम्। ऐं क्लीं सौः सततं बाला मामूर्ध्वदेशतोऽवतु। विद्वन्ता भैरवी बाला भूमौ मां सर्वदावतु। इति ते कवचं पुण्यं त्रैलोक्यमङ्गलं परं। सारात् सारतरं पुण्यं महाविद्यौघविग्रहम्। अस्य हि पठनान्नित्यं कुबेरोऽपि धनेश्वरः। इन्द्राद्याः सकला देवाः पठनाद्धारणाद्यतः। सर्वसिद्धीश्वराः सन्तः सर्वैश्वर्यमवाप्नुयुः। पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव पठेत् सकृत्। संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात्। प्रीतिमान्योन्यतः कृत्वा कमला निश्चला गृहे। वाणी च निवसेद्वक्त्रे सत्यं सत्यं न संशयः। यो धारयति पुण्यात्मा त्रैलोक्यमङ्गलाभिधम्। कवचं परमं पुण्यं सोऽपि पुण्यवतां वरः। सर्वैश्वर्ययुतो भूत्वा त्रैलोक्यविजयी भवेत्। पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा। बहुपुत्रवती भूत्वा वन्ध्यापि लभते सुतम्। ब्रह्मास्त्रादीनि शस्त्राणि नैव कृन्तन्ति तं जनम्। एतत्कवचमज्ञात्वा यो जपेद्भुवनेश्वरीं। दारिद्र्यं परमं प्राप्य सोचिरान्मृत्युमाप्नुयात्। ॐ इति श्रीरुद्रयामले तन्त्रे पार्वतीश्वरसंवादे त्रैलोक्यमङ्गलं नाम भुवनेश्वरी कवचं समाप्तम्। ॐ तत्सत्। जगदम्बार्पणमस्तु।